न मन्त्रं नो यन्त्रं तदपि च न जाने स्तुतिमहो न चाहानं ध्यानं तदपि च न जाने स्तुतिकथा न जाने मुद्रास्ते तदपि च न जाने विलपनम् परं जाने माता त्वदनुशरणं क्लेशहरणम् विधेरज्ञानेन द्रविणविरहेणालसतया विघेया शक्यत्वात् तव चरणयोर्याजुरिरभूत् तदेतशन्तव्यम् जननि सकलोद्धारिणि शिवे कुपुत्रो जायेत क्वचिदपि कुमाता न भवति पृथिव्यां पुत्रास्ते जननि बहवः सन्ति